प्रियाः वार्तावली वीक्षकाः नमो नमः। अद्य अस्मत्समक्षं वार्तावल्याः साक्षात्कारसरण्यां कश्चन विशिष्टः विद्वद्धूरिणः राजमानः अस्ति, येन अचिरमेव वस्तुतः भारतप्रशासनेन दीयमानः यः विशिष्टः सम्मानः अस्ति पद्मश्रीरूपः सः अर्जितः। तस्य नाम अस्ति वस्तुतः असौ बहु श्रुतः, साम्प्रतं वस्तुतः येन विशिष्टा कीर्तिः अपि अधिगता। सः तथा विधः जनः अस्ति अद्य अस्मत्समक्षं प्रोफेसर् वेम्पटिकुटुम्बशास्त्रिवर्यः। नमो नमः। नमो नमः। सर्वादौ अहं ज्ञातुकामः यत् साम्प्रतमेव भवता पद्मश्री सम्माननं तावत् अर्जितमस्ति। कथमिव स्वके दायित्वे साम्प्रतं परिवर्तनं वीक्षते भवान्? मन्ये दायित्वविषये परिवर्तनविषयकः प्रश्नं भवान् एक एव अद्यपर्यन्तं कृतवान् अस्ति। सर्वे कथमनुभवति इत्येव पृच्छन्ति स्म। अनुभवस्तु समान एव सर्वेषां। सन्तोषेण सह एतादृशविशिष्टप्रशस्तीनां प्राप्त्या किञ्चित् दायित्वम् अधिकं भवति। सत्यं। सामाजिकं, सांस्कृतिकं, शिक्षाविषयकं। अतः अस्मदादीनां ये सर्वतः निवृत्तिमार्गे प्रवेष्टुम् उद्युक्ताः वर्तामहे, तेषां पुनः अत्यधिकप्रवृत्तिमार्गे अपि इतस्ततः गन्तव्यं भवति इति तेन किञ्चित् मनसि पुनः कथा पुनः आरब्धा इतिवत् एका भावना जाता। परन्तु तेन द्विगुणितोत्साहेन अस्मत् शक्त्यनुसारं पूर्वं साधितं यत् तदपेक्षया बहुगुणं किञ्चित् साधितुं मनः प्रवर्तते। ईश्वरेच्छा कथमस्ति न जाने। वस्तुतः संस्कृतसेवा भवता नाम बहु कृता अस्ति, कुलपतित्वमपि निर्व्यूढं। पुनरपि अहं प्रष्टुकामः यत् काः संस्कृतस्य द्वितीयाः विशेषताः याः भवन्तं सततं प्रेरितवत्यः अथ साम्प्रतमपि प्रेरयन्ति इति? गम्भीरप्रश्नं पृष्ट्वा निमेषद्वयं ददाति चेत् घण्टाद्वयेन समाधातव्यं भवति अत्र। संस्कृतं तु यावदधिकं वयं संस्कृते निमज्जनमात्मनः कुर्मः तावदधिकं गम्भीरम् अगाधं च तद्भवति। सत्यं। विशिष्य एकतः साहित्यम्, एकतः शास्त्राणि इति द्वयं वर्तते। साहित्येपि अस्माकं यत् साहित्यं वर्तते तद् उच्चकोटिकं वर्तते। यस्मात् एकस्मादपि श्लोकात् एकस्य पदस्य परिवर्तनं कर्तुं वयं न शक्ताः। एकं पदं परिवर्तयामश्चेत् स श्लोकः नष्ट एव भवति। तादृश उच्चकोटिक साहित्यसम्पत्तिः अस्मभ्यं दत्ता वर्तते। अतः तेन मनसः विलक्षणः, अनितरसाधारणः, अनन्यलभ्यः कश्चन अनुभवविशेषस्तु भवत्येव। शास्त्रेषु तु केवलम् एतदेव कथयामि, कम्प्यूटर् इत्यादि शास्त्रेषु यत् निशितपरीक्षणपूर्वकम् अत्यन्तसूक्ष्मातिसूक्ष्म विषयपरिग्रहणं कृत्वा कोडिङ्ग् इत्यादिकं करणीयं वर्तते इति अद्यत्वे तु सर्वे जानन्ति। अहं केवलं दर्शकमहोदयान् एतदेव निवेदयामि, अस्माकं शास्त्रीयसिद्धान्तानां परीक्षणे तादृशी एव पद्धतिः अवलम्बिता वर्तते। एकमपि सूक्ष्मांशम् अस्माकं मूलग्रन्थकर्तारो वा व्याख्यातारो वा न परित्यक्तवन्तः। सर्वमेतद् अवगन्तव्यं चेत् केवलम् एकजन्म पर्याप्तं नास्ति। पर्याप्तं कुत्र, अंशतः अपि पर्याप्तं न भवति। सत्यं। वस्तुतः आधुनिकाः युवानः ये सन्ति, ये साम्प्रतं केवलं संस्कृतं प्रति मुग्धमानसाः एव, तान् उद्दिश्य भवान् किं सन्दिशेत् यत् वस्तुतः संस्कृतस्य प्रासङ्गिकता नाम विलक्षणतादिसन्दर्भं पुरस्कृत्य कथम् अस्ति, का अस्ति प्रासङ्गिकता वस्तुतः? अहं प्रासङ्गिकतां वदामि, शृणुयात् कः। अपि च प्रासङ्गिकता तु संस्कृतस्य सार्वकालिकी। यतोहि संस्कृते विद्यमानवेदसाहित्यमारभ्य लौकिकसाहित्यमपि भवतु, शास्त्राण्यपि भवन्तु, एकं कालखण्डं वा नो चेत् इदानीम् अपेक्षित प्रगतेः अनुकूलं वा चिन्तयित्वा किमपि न लिखितवन्तस्ते। ते शाश्वतधर्माणां विषये चिन्तनं कृतवन्तः। ये धर्माः
चतुर्दश भुवनानां भूमेः मनुष्यसन्ततेः पर्यावरणस्य समग्रविश्वस्यापि धारकाः भवन्ति। तादृशधर्मविषये अस्माकं चिन्तनं प्रवृत्तम्। अतः संस्कृतस्य प्रासङ्गिकता इति प्रश्नः एव निरर्थकः। संस्कृतं तु सार्वकालिकप्रासङ्गिकं, न तु अद्य इति श्वः इति। परन्तु एतदेव अहं निवेदयामि, प्रयोजनमुपलक्ष्य क्रियमाणसाधनया सह किञ्चित् सार्वकालिकप्रयोजनसिद्ध्यर्थमपि साधना करणीया वर्तते। अनया दृष्ट्या तादृशी साधना यदा करणीया भवति तर्हि संस्कृतमेव तदर्थं प्रभवति इति अहं विनिवेदयितुम् इच्छामि। वस्तुतः आधुनिकाः ये सन्ति ते भारतीयज्ञानपरम्परा मुखेन संस्कृतं प्रति नाम गन्तुकामाः, नाम इदानीं ते तथा दृश्यमानाः सन्ति। भारतीयज्ञानमुखेन ते संस्कृतं प्रति नाम गच्छन्तः सन्ति। तत्रापि परन्तु पृष्ठपेषणम् अधिकं जायमानमस्ति। एवं कथञ्चित् अनुभूतिः तत्र भवतः अस्ति वा? तत्र कः परिष्कारः? वस्तुतः इण्डियन् नालेड्ज् सिस्टम्स् सर्वे अपि संस्कृतमाध्यमेनैव सन्ति। अतः कञ्चित् कालं यावत् अनुवादग्रन्थाश्रयरूपेण यद्यपि ते IKS पर्स्यू कुर्वन्ति, तथापि कालान्तरे संस्कृतं प्रति तैः आगन्तव्यमेव भवति। अतः संस्कृतस्य किञ्चित् भविष्यम् उज्ज्वलं मया अनुभूयते। पृष्ठपेषणविषये किं भवति, अपरिहार्यं तद्भवति, किञ्चित् दूरम् अपरिहार्यं भवति। अस्माकं ग्रन्थेषु अपि पृष्ठपेषणव्यवहाराः सन्ति। यदि दुरूहः विषयः न दुरूह इत्येव न, प्राथमिकांशम् अनुक्त्वा उपरिष्टात् अंशं वक्तुं न शक्नोति। तर्हि प्राथमिकांशः द्वित्रिवारं यदा उक्तः पृष्ठपेषणं तु भवति। शास्त्रग्रन्थेष्वपि वयम् अनुभवामः, तथा नास्ति। परन्तु केवलं ये जनाः अत्र प्रवर्तन्ते, मम तेषु एषैव प्रार्थना वर्तते यत् झटिति निगमनादिकं न कुर्वन्तु, परीक्ष्य कुर्वन्तु। यद्वदन्ति IKS विषये तत् सम्यग्रूपेण परिशोध्य परीक्ष्य कुर्वन्तु। एक बॉडी भवेत्, अखिल भारतस्तरीय एक संस्था भवेत्, या संस्था एतत् IKS इन्पुट्स् इति ये वर्तन्ते तेषां प्रामाणिकता विषये परीक्ष्य प्रवर्तनार्थम् आदिशेत्। तेन किं भवति, किञ्चित् प्रामाणिकता वर्धिष्यते। नो चेत् यस्य हस्ते यत् पुस्तकम् उपलब्धं तत् पुस्तकमेव प्रमाणं नास्ति चेत् तदवलम्ब्य सः किञ्चित् वदति चेत् अप्रमाणमेव सर्वं भवति। परन्तु कार्यारम्भस्तरे एते दोषा इति न गणनीयाः। कार्यारम्भः सर्वोऽपि यस्मिन्नपि कस्मिन् क्षेत्रे एवमेव भवति। आरम्भस्तु जातः, गच्छता कालेन गङ्गापि प्रवाहशीलकारणात् निर्मला भवति। यदि प्रवाह एव न भवति गङ्गायाः तर्हि मालिन्यं स्यात्, तर्हि मलिना एव भवति। तर्हि एवमपि ज्ञानगङ्गा अपि प्रवृत्ता वर्तते। यदा प्रवृद्धा भवति, प्रवहति सम्यक्, कालेन सैव निर्मला भवति इत्याशया एव अस्माभिर्भाव्यम्। अस्तु, बहु सम्यक् महोदय। वस्तुतः अन्तिमः मम प्रश्नः साम्प्रतं यत् आधुनिकाः युवानः अथवा नाम आधुनिकः समाजः संस्कृतं प्रति इतोपि अभिमुखः स्यात्, तदर्थं नाम अनेके तत्र पदक्षेपाः विधीयमानाः सन्ति एव। तथापि भवतः यतोहि अनुभवः विशालः, तर्हि स्वानुभवपुरस्सरं किमपि विशिष्टं तथ्यं ज्ञापयितुम् अर्हति भवान्? मम एकैव प्रार्थना वर्तते, कालानुसारं काश्चन विद्याः अधीतव्याः वर्तन्ते, तेऽपि न उपेक्ष्याः। यतोहि तासामेव कारणात् किञ्चित् समाजस्य राष्ट्रस्यापि उन्नतिर्जायमाना वर्तते। तत्र न्यूना दृष्टिः न करणीया। परन्तु तेन सह यथावकाशं यथाशक्ति किञ्चित् रुचिं वर्धयित्वा संस्कृतमपि अध्येयं, येन आत्मा संस्कृतो भवति, आत्मनः सन्तोषो जायते। कालान्तरे संस्कृते विद्यमानविचाराणाम् अभिनव अद्यतनयुगे कथं प्रवर्तनमित्यत्र काश्चन आनुकूल्यताः भवितुमर्हन्ति।
एवं बहु शुभनम् आचार्याः अत्र भवता विशिष्य वार्तावल्यै समयः प्रदत्तः तदर्थम् अहं भवते तत्र वार्तावलीगणपक्षतः अथ समेषां दर्शकानां पक्षतः अत्र भवते पुनरपि धन्यवादान् विज्ञापयामि। नमो नमः। नमस्करोमि।